श्री आदित्य हृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यति तस्य, सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव, दारिद्र्यं हरति ध्रुवं, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदश्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टुप छन्दः श्री सूर्य नारायणो देवता हरितहयरथं दिवाकरं घृणरिति बीजं नमो भगवते जितवैश्वानर जात वेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोग निवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु न विन्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां नसेत् भानुं मुखे वै भास्करं न्यसेत् प्रजन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे नसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहोस्तु पूषणं चैव मित्रं वै पृष्ठतो नसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावोष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे नसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं नसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। मूर्धनि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः प्रजन्याय नमः, जिह्वायां तीक्ष्णाय नमः, कंठे सुवर्णरेतसे नमः, स्कन्धयोः तिग्मतेजसे नमः, बाहो पूषणाय नमः, पृष्ठे मित्राय नमः, दक्षहस्ते वरुणाय नमः, वामहस्ते त्वष्टारं नमः, हस्तो उष्णकराय नमः, हृदये भानुमते नमः, स्तनयोः महातेजसे नमः, उदरे आदित्याय नमः, पृष्ठे अर्घमणाय नमः, नाभो विद्यादादित्याय नमः, कट्यां हंसाय नमः, ऊर्वोः रुद्राय नमः, जाह्नोः गोपतये नमः,
जङ्घयो सवित्रे नमः पादयो विवस्वते नमः गुल्फयो प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यंतरे भगाय नमः। हे सूर्यसहस्रांशो तेजो राशि जगत्पदे अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर ओम घृणिः सूर्य आदित्य अग्निमीले नमस्तुभ्य मेषतूर्यस्वरूपिणे अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषांपते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तुते धवलाम्भोरुहणं डाकनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृत्साक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तमं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री आदित्य द्वादश नाम स्तोत्रम् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवत सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिरश्वस्य अष्टमं तु विभावसुः नवम दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नर दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री सूर्य दिव्य कवच स्तोत्रम् ओम अस्य श्री सूर्यनारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सूं बीजं ह्रीं शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरु नाभिं वेदान्तगोचरः द्युम्मणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वांगं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजा प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयपस्मारकुष्ठादि गुल्मव्याधि विवर्जितः
सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्यात् विचक्षणाः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्णऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु न विन्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां नसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे नसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावोष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे नसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं नसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। मूर्धनि अर्काय नमः। ललाटे रवये नमः। करयोः सूर्याय नमः। कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः प्रजन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कंठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहो पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तो उष्णकराय नमः। हृदये भानुमते नमः।
स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभो विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नवो गोपतये नमः जङ्घयो सवित्रे नमः पादयो विवस्वते नमः गुल्फयो प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यंतरे भगाय नमः। हे सूर्यसहस्रांशो तेजो राशि जगत्पदे अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर ओम घृणिः सूर्य आदित्य अग्निमीले नमस्तुभ्यं मेषतूर्यस्वरूपिणे अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषां पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तुते धवलाम्भोरुहणं डाकनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृत्साक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तमं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री आदित्य द्वादश नाम स्तोत्रम् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवत सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिरश्वस्य अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नर दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री सूर्य दिव्य कवच स्तोत्रम् ओम अस्य श्री सूर्यनारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोम बीजं ह्रीं शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरु नाभिं वेदान्तगोचरः द्युम्मणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वांगं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजा प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं
यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयपस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्यात् विचक्षणाः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदश्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्णऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु न विन्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां नसेत् भानुं मुखे वै भास्करं न्यसेत् प्रजन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे नसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहोस्तु पूषणं चैव मित्रं वै पृष्ठतो नसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावोष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे नसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं नसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। मूर्धनि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः प्रजन्याय नमः, जिह्वायां तीक्ष्णाय नमः, कंठे सुवर्णरेतसे नमः,
स्कन्दयोः तिग्मतेजसे नमः। बाहुपूषणाय नमः। पृष्ठे मित्राय नमः। दक्षहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकराय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभो विद्यादादित्याय नमः। कट्यां हंसाय नमः। ऊर्वोः रुद्राय नमः। जान्हो गोपतये नमः। जङ्घयो सवित्रे नमः। पादयो विवस्वते नमः। गुल्फयो प्रभाकराय नमः। सर्वांगे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघ्नंसाय नमः। अभ्यंतरे भगाय नमः। एहि सूर्यसहस्रांशो तेजोराशि जगत्पदे अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर। ओम घृणिः सूर्य आदित्य अग्निमीले नमस्तुभ्यं मेषतूर्यस्वरूपिणे अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषांपते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तुते। धवलाम्भोरुहणं डाकनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृत्साक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तमं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री आदित्य द्वादश नाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिरश्वस्य अष्टमं तु विभावसुः नवम दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नर दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री सूर्य दिव्य कवच स्तोत्रम्। ओम अस्य श्री सूर्यनारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता सोम बीजं ह्रीं शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरु नाभिं वेदान्तगोचरः द्युम्मणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः जङ्घे पातु सहस्रांशुः
पादु सर्वसुरार्चितः सर्वांगं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजा प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयपस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्यात् विचक्षणाः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदस्वाय नमः ॐ विभावसवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्णऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः अर्कं तु मूर्धनि विन्यस्य ललाटे तु न विन्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां नसेत् भानुं मुखे वै भास्करं नसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे नसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहोस्तु पूषणं चैव मित्रं वै पृष्ठतो नसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावोष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे नसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं नसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः मूर्धनि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः
कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः प्रजन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कंठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहु पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकराय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभो विद्यादादित्याय नमः। कट्यां हंसाय नमः। ऊर्वोः रुद्राय नमः। जाह्नौ गोपतये नमः। जङ्घयो सवित्रे नमः। पादयो विवस्वते नमः। गुल्फयो प्रभाकराय नमः। सर्वांगे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघ्नंसाय नमः। अभ्यंतरे भगाय नमः। हे सूर्यसहस्रांशो तेजो राशि जगत्पदे अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर। ओम घृणिः सूर्य आदित्य अग्निमीले नमस्तुभ्यं मेषतूर्यस्वरूपिणे। अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषां पते। सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने। जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृत्साक्षिणे। नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तमं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री आदित्य द्वादश नाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवत सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः। सप्तमं हरिरश्वस्य अष्टमं तु विभावसुः। नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नर। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री सूर्य दिव्य कवच स्तोत्रम्। ओम अस्य श्री सूर्यनारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता सूं बीजं ह्रीं शक्तिः यां कीलकां। श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरु
नाभिं वेदान्तगोचरः द्युम्मणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजा प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयपस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्यात् विचक्षणाः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदश्वाय नमः ॐ विभावसवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्णऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् प्रजन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावोष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे नसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु
दिग्विदिक्षु भगं नसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः मूर्धनि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः प्रजन्याय नमः जिह्वायां तीक्ष्णाय नमः कंठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहो पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तो उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभो विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नवो गोपतये नमः जङ्घयो सवित्रे नमः पादयो विवस्वते नमः गुल्फयो प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यन्तरे भगाय नमः एहि सूर्यसहस्रांशो तेजो राशि जगत्पदे अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर ओम घृणिः सूर्य आदित्य अग्निमीले नमस्तुभ्यं मेषतूर्यस्वरूपिणे अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषां पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तुते धवलाम्भोरुहणं डाकनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृत्साक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तमं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री आदित्य द्वादश नाम स्तोत्रम् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिरश्वस्य अष्टमं तु विभावसुः नवम दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नर दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री सूर्य दिव्य कवच स्तोत्रम् ओम अस्य श्री सूर्यनारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सूं बीजं ह्रीं शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्
नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरु नाभिं वेदान्तगोचरः द्युम्मणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजा प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयपस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्यात् विचक्षणाः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति।